गुलम्मा मुरगये वेदं सर्वं जतवदं जतभाव्यं मावदामिदतेतानो जदन्नेनादरोहते एतावानजनै मादोयाय स्वपूर्गः पादो जविद्वा भूतानि दर्वादजामृतं दिवे दर्वादोदौदेत्वर्गः पादोजया नानजने अवे ततो विराट जायत विराटो अधिमूर्गः जदानो अतिर्जितपदाधो विमतो पुरः तस्मादज्ञा सर्वोत्तरजात ब्रह्मा पदोदाजक्रेवायब्दानारुण्णागराम्याजते तस्मादज्ञा सर्वोत्तरजात रामानिधिगिरे सन्दामुदितगिरे तस्मादस्वाजायन्ते तेजोभयादतः गावो अजगिरे तस्मादस्माजाताजावयादं जग्यम्बरैरोजन्मुरगञ्जातमकृतः तेन देवाय यजे जलमुरगं व्यजतो गदितापकल्पयन्नामुखं गमशाजेयं बाहुगं मोरोपादावचेदे ब्राह्मणो समुखमाजेन् बाहुराजन्यः कृतः ततस्य चतुर्वेशः पतिभान् गोत्रो चन्द्रमा मनसो जातसोजाय स प्राणसमुखादग्निर्जायत भूमितः श्रोत्राददारोगानगर्भयन्नाजरपुरेण विगाधेवाजगमतन्वता